Saptashati is one of the most significant stotras of the followers of Goddess Mother, and it has been composed within the Markandeya Purana. It consists of 567 shlokas divided into 13 adhyayas, and since it contains 700 mantras, this is known as Saptashati or Durga Saptashati. This Saptashati contains the biographies of Shri Mahakali, Shri Mahalakshmi and Shri Mahasaraswati, the three forms of Goddess Mother. On listening or reciting the Saptashati shlokas, the devotee gains strength in the form of Shri Mahakali, wealth in the form of Shri Mahalakshmi, and intelligence in the form of Shri Mahasaraswati. Devi Kavach is in the praise of Shri Mahakali, Argala Stotram is in the praise of Shri Mahalakshmi, and Kilak Stotram is in the praise of Shri Mahasaraswati. Presenting to you Devi Kavacham, Devi Argala Stotram, Devi Kilak Stotram, and Devi Saptashati Stotram. अथ चण्डिकवचम् श्री गणेशाय नमः, श्री सरस्वत्यै नमः, श्री गुरुभ्यो नमः, श्री कुलदेवतायै नमः। अभिघ्नमस्तु। ॐ नारायणाय नमः, ॐ नराय नरोत्तमाय नमः, ॐ महाकालीदेव्यै नमः, ॐ महालक्ष्मीदेव्यै नमः, ॐ महासरस्वतीदेव्यै नमः, ॐ वेदव्यासाय नमः। अस्य श्री चण्डिकवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं। श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ यद्गुह्यं परमल्लोके सर्वरक्षाकरं नृणां, यन्यकस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्म उवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं, देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च, द्वितीयं ब्रह्मचारिणी, तृतीयै चन्द्रघण्टेति, कुष्माण्डेति चतुर्थकम्। पञ्चमं स्कन्दमातेति, षष्ठं कात्यायनीति च, सप्तमं कालरात्रिश्च, महागौरीति चाष्टमम्। नवमं सिद्धिदात्री च, नवदुर्गा प्रकीर्तितः, उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे, विषमे दुर्गमे चैव भयार्ताः शरणं गताः। न तेषां जायते किञ्चित् अशुभौ रणसङ्कटे, नापदन्तस्य पश्यामि शोकदुःखभयं नहि। यैस्तु भक्त्या स्मृता नूनं तेषां सिद्धिप्रजायते, ये त्वां स्मरान्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना, ऐन्द्री गजसमारूढा वैष्णवी गरुडासना।
महेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुलाः शङ्खचक्रं गदां शक्तिं हलैं च मुसलायुधम् खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानाम् अभयाय च धारयन्त्यायुधा नित्यं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराहि नैऋत्यां खड्गधारिणी प्रतिञ्चां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीचां पातु कौमारी ईशान्या शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् हस्तात् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शववाहना जया मे अग्रतस्थातु विजया स्थातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखां मे द्योतिनी रक्षेत् उमामूर्ध्नि व्यवस्थिता मालाधारी ललाटे च भ्रुवो रक्षेत् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टां च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायै च सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका घण्टिकाय चित्रघण्टाय च महामाया च तालुके कामाक्षी चिबुकौ रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिःकण्ठे नलिकान्नलकूवरी स्कन्धयोः खड्गिनी रक्षेत् बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलिस्तथा नखाञ्चूलेश्वरी रक्षेत् कुक्षो रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदये ललिता
ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेन्द्रं गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्गे महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादौ चामिततेजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी नखान्दंष्ट्राक्कराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान् अस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तै च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यानम् उदानै च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराही धर्मरक्षतु वैष्णवी यशः कीर्ति च लक्ष्मी च धनं विद्या च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशुं मे रक्ष चण्डिके पुत्रान् रक्षेत् महालक्ष्मी भार्यां रक्षतु भैरवी पन्थान् सुपथा रक्षेन्मार्गक्षेमकरी तथा राजद्वारे रक्षेत् विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानौ वर्जितं कवचेन तु तत्सर्वरक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदिच्छेच्छुभमात्मनः कवचेन्नावृतो नित्यै यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यै चिन्तयते कामन् तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यै त्रिसन्ध्यौ श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येऽप्यपराजितः जीवेत् वर्षशतं साग्रम् अपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः
स्थावरै जङ्गमै चैव कृत्रिमै चापि यद्विषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराख्येचराश्चैव जलजाश्चोपदेशिकः सहजाकुलजामालाश्चाकिनी डाकिनी तथा अंतरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेतालाः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञ स्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशती चण्डी कृत्वा तु कवचं पुरा यावत् भूमण्डलं धत्ते सशैलवनकाननम् तावत् तिष्ठति मेदिन्यां सन्ततिपुत्रपौत्रिकी देहान्ते परमौ स्थानै यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमौ रूप शिवेन सह मोदते इति वाराहपुराणे हरिहरब्रह्मविरचितं देव्याः कवचम् अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुऋषिः अनुष्टुप्छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तुते दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तुते। जयत्वं देवी चामुण्डे जय भूतार्तिहारिणी जयत्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वागते देवी कालरात्रि नमोऽस्तुते जय सर्वागते देवी कालरात्रि नमोऽस्तुते। मधुकैटभविद्रावि विधातृवरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि। महिषासुरनिर्नाशी विधात्री वरदे नमः महिषासुरनिर्नाशी विधात्री वरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि। रक्तबीजबधे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि। शुम्भस्य निशुम्भस्य धूम्राक्षस्य च मर्दिनी शुम्भस्य निशुम्भस्य धूम्राक्षस्य च मर्दिनी
देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वन्त्वां चण्डिके व्याधिनाशिनी स्तुवद्भ्यो भक्तिपूर्वन्त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्चयन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि देवि परमं सुखं देहि सौभाग्यमारोग्यं देहि देवि परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विशतान्नाशं विधेहि बलमुज्जकैः रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणं विधेहि परमां सुखं विधेहि देवि कल्याणं विधेहि परमां सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्न निकृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जलं कुरु विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जलं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि
यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वत्भक्त्या त्वमम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचल सुतानाथ संस्तुते परमेश्वरी हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि इंद्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचंड दोर्दंड दैत्यदर्प विनाशिनी देवी प्रचंड दोर्दंड दैत्यदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तजनोत्ताम दत्तानन्दोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वकामांश्च देहि मे पुत्रान् देहि धनं देहि सर्वकामांश्च देहि मे रूपं देहि जयं देहि यशो देहि द्विषो जहि रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवां तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् अस्य श्री कीलकस्तोत्रमन्त्रस्य शिवऋषिः अनुष्टुपछन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विनायस्तु मन्त्राणामपि कीलकं सोऽपि क्षेममवाप्नोति सततं चाप्यतत्परः सिद्ध्यन्तुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतान्नित्यं स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना चाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकशङ्कानि
सर्वमेवमिदौ शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यै चकारसः समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणा। सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। यो निष्किलां विधायैनां नित्यै जपति सुस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते वने। न चैवाप्यटतस्तस्य भयं क्वापि हि जायते। नापमृत्यो वशं याति मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन चाप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यै यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिपरो मोक्षः स्तूयते सा न किञ्जनैः। इति श्रीभगवत्याकीलकस्तोत्रम्। या माया मधुकैटभप्रमथनी या महिषासुरन्मूलिनी या धूम्रेक्षणचण्डमुण्डमैहनी या रक्तबीजनाशिनी शक्तिशुम्भनिशुम्भदैत्यदलिनी या सिद्धिलक्ष्मीपरा सा चण्डी नवकोटिमूर्तिसहिता मां पातु विश्वेश्वरी। स्तुता सुरैर्पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुष्वरी। शुभानि भद्राण्यपि हन्तु चापदः या साम्प्रतै चौद्धतदैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते करोतु सा नः शुभहेतुष्वरी। शुभानि भद्राण्यपि हन्तु चापदः या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः करोतु सा नः शुभहेतुष्वरी। शुभानि भद्राण्यपि हन्तु चापदः सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोऽस्तुते। शरणागतदीनार्तपरित्राणापरायणे सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी
दुर्गे देवी नमोऽस्तु ते।